అశ్వద్ గురుభుయే నమ శ్రీమాత్రే నమ అమ్మవారి దివ్యపాద నమస్కారం చేసుకుంటూ వీడియోలోకి వెళ్ళిపోదాం సొంత ఇల్లు కట్టుకోవాలని ఉండదు చెప్పండి సొంత ఇల్లు కళగా మిగిలిపోయిన కొన్ని కుటుంబాలు నాకు తెలుసు అలాగే ఈ సంపుటీకరణ మంత్రం ద్వారా కూడా ఆ కళని సాకారం చేసుకున్న వాళ్ళు కూడా నాకు తెలుసు అయితే ఎవరైతే ఈ లలితా సహస్రనామాల్లో ఉన్నటువంటి అత్యద్భుతమైన ఇది మిగతా సంపుటీకరణాల మంత్రాలకి ఈ మంత్రానికి కాస్త తేడా ఉంది గమనించుకుని అలాగే ఉచ్చరించారంటే ఖచ్చితంగా అంటే ఖచ్చితంగా ఏడాది తిరిగేలోగా మీరు సొంత ఇంట్లో ఉంటారు అందుచేత ఇల్లు కట్టుకోవాలి ఆ కళ నెరవేరాలి అన్న కోరుకున్న వారు ప్రతి రోజు కూడా అమ్మవారిని మారేడాకులతో పూజ చేయాలి మారేడాకులతో వరుసగా తొమ్మిది రోజులు మీకు వీలున్నప్పుడే కొన్ని వరుసగా తొమ్మిది రోజులు కుదరదు లేకపోతే ప్రతి రోజు కుదరదు అనుకున్న వాళ్ళు మీకు ఎప్పుడు వీలైతే అప్పుడు మీ అవకాశాన్ని చూసుకుని ప్రశాంతంగా మారేడాకులతో అమ్మవారికి పూజ వీలైన సార్లు చేసుకోండి అలాగే ఈ సంపుటీకరణ మంత్రాన్ని జపం చేయండి ఒకవేళ మారేడాకులతో పూజ చేసుకోవడానికి అవకాశం లేని వారు మీరు మామూలుగా అమ్మవారి దగ్గర ఆవునేతి దీపారాధన చేసుకొని అయితే అమ్మవారికి ప్రతినిత్యము పూజ చేసుకుంటారో అలా చేసేసుకొని ఈ మంత్రాన్ని చదవండి మీరు చేయవలసిందల్లా నేను నూట ఎనిమిది సార్లు ఈ మంత్రాన్ని చాంటింగ్ చేసే పెడతాను కాబట్టి మీరు వీడియో ఆన్ చేసుకుని ఆ మంత్రాన్ని నాతో పాటు అనుకుంటూ ఉండండి అలా నూట ఎనిమిది అయ్యేసరికి ఆటోమేటిక్గా వీడియో అయిపోతుంది అనమాట అందుచేత మీకు సంఖ్య మీద దృష్టి కంటే అమ్మవారి మీద దృష్టి నిలబడుతుంది కాబట్టి అమ్మవారి యొక్క ముఖ అరవిందాన్ని చూస్తూ ఈ నామాన్ని చదవండి ఖచ్చితంగా అంటే ఖచ్చితంగా మీరు సొంత ఇల్లు కట్టుకుని తీరతారు ఇది నా వాక్కు కాదు వసిన్యాది దేవతల యొక్క మాట అనమాట మనం మంత్రచపనలోనికి వెళ్ళిపోదాం ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమ ఓం హ్రీం నిరుపాధే హ్రీం నమ ఐం హ్రీం శ్రీం శ్రీమాత్రే నమ ఐం హ్రీం శ్రీం శ్రీమాత్రే నమ హ్రీం నిరుపాధే హ్రీం నమ ఐం హ్రీం శ్రీం శ్రీమాత్రే నమ ओम ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम ह्रीं श्रीं श्रीमात्रे नमः ओम आयम ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम ह्रीं श्रीं श्रीमात्रे नमः ओम आयम ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रीम श्रीम श्री मात्रे नमः ओम आयम रीम श्रीम श्री मात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रीम श्रीम श्री मात्रे नमः ओम आयम रीम श्रीम श्री मात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रीम श्रीम श्री मात्रे नमः ओम आयम रीम श्रीम श्री नमः ओम ह्रीम निरुपाधये ह्रीम नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम ह्रीम निरुपाधये ह्रीम नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम ह्रीम निरुपाधये ह्रीम नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाथये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः

ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः

ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम रेम श्रीम श्रीमात्रे नमः ओम आयम रेम श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रेम श्रीम श्रीमात्रे नमः ओम आयम रेम श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रेम श्रीम श्रीमात्रे नमः ओम आयम रेम श्रीम श्रीमात्रे नमः ओम ह्रीं निरूपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरूपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरूपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः

ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम ह्रीम निरपाधये ह्रीम नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम ह्रीम निरपाधये ह्रीम नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम आयम ह्रीम श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाथये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम आयम ह्रीं श्रीम श्रीमात्रे नमः ओम ह्रीं निरूपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरूपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरूपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ <mí> ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम रेम 3 श्री मात्रे नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम आयम रेम श्रीम श्री नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाथये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाथये ह्रीं नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम रेम श्रीम श्री मात्रे नमः ओम आयम रेम श्रीम श्री नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम् रेम श्रीम श्रीमात्रे नमः ओम आयम् रेम श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम् रेम श्रीम श्रीमात्रे नमः ओम आयम् रेम श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम आयम् रेम श्रीम श्रीमात्रे नमः ओम आयम् रेम श्रीम श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम ह्रीं निरपाधये ह्रीं नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ ह्रीं निरुपाधये ह्रीं नमः ओम आयम रीम श्रीम श्रीमात्रे श्री वमाये नमः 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 లోకా సమస్తా సుఖన భవంతు మరి ఒక అద్భుతమైన వీడియోతో మళ్ళీ కలుసుకుందాం అంతవరకు నమస్కారం